ॐ अस्य श्रीकालिका कवचस्य भैरवऋषिः अनुष्ठुप् श्रीकालिका देवता शत्रुसंहारार्थजपे विनियोगः। ध्यायत काली महामायां त्रिनेत्रां बहुरूपिणी चतुर्भुजां लहलजिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसंघविदारिणी नरमुण्डं तथा खड्गं कमलं च वरं तथा निर्भयं रक्तवदनां दंष्ट्रालिघोररूपिणी सात्यहासाननां देवी सर्वदा च दिगम्बरीं श्वासन् स्थितां कालीं मुण्डे माला विभूषिताम् इति ध्यात्वा महाकालीं ततस्तु कवचं पठेत्। ॐ कालिका घोररूपा सर्वकामप्रदा शुभा सर्वदेव अस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं रूपिणी चैव ह्रां ह्रीं ह्रां रूपिणी तथा ह्रां ह्रीं छौं छौं स्वरूपा सा सदा शत्रुं विदारयेत्। श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचिनी हुं रूपिणी महाकाली रक्षास्मान् देवी सर्वदा। यया शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियाम्। ब्राह्मी शैवी वैष्णवी च वाराही नारसिंहिका कौमार्येन्द्री च चामुण्डा खादन्तु मम विधिवसः। सुरेश्वरी घोररूपा चण्डमुण्डे विनाशिनी मुण्डे मालावृताङ्गी च सर्वतः पातु मां सदा। ह्रीं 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 कालिके घोरे दंष्ट्वा रुधिरप्रिये रुधिरापूर्णवक्त्रे च रुधिरेणावृतस्तनी मम शत्रुन् खादय खादय हिंस हिंस मारय मारय भिन्धि भिन्धि छिन्धि छिन्धि उच्चाटय उच्चाटय द्रावय द्रावय शोखय शोखय स्वाहा। ह्रां ह्रीं कालिकाय मदीय शत्रुन् समर्पयामि स्वाहा। ॐ जय जय किरि किरि किटि किटि कटे कटे मन्द मन्द मोहय मोहय हर हर मम रिपुण ध्वंस ध्वंस भक्षय भक्षय त्रोटय त्रोटय यातु धानान् चामुण्डे सर्वजनान् राज्ञो राजपुरुषान् स्त्रियो मम वश्यान् कुरु कुरु तनु तनु धान्यं धनं मिश्रान् गजान् रत्नानि दिव्यकामिनी पुत्रान् राजश्रियं देहि यच्छ छां छिं छुं छें छौं छ स्वाहा। इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा ये पठन्ति सदा तेषां ध्रुवं नशयन्ति शत्रवः वैरनहि प्रलयं यान्ति व्याधिता वा भवन्ति हि बलहीनाः पुत्रहीनाः शत्रवस्तस्य सर्वदा। सहस्रपठनात् सिद्धिः कवचस्य भवेत् तदा तत् कार्याणि च सिद्धयन्ति यथा शङ्करभासिताम्। अश्मशानाङ्गरमादाय चूर्णे कृत्वा प्रयत्नतः पादोदकेन पिष्ट्वा तल्लिखल्लोहशलाकया भूमौ शत्रुणहीनरूपानुत्तरा शिरसस्तथा हस्तं गत्वा तु हृदये कवचं तु स्वयं पठेत्। शत्रोः प्राणप्रतिष्ठां तु कुर्यान् मन्त्रेण मन्त्रवित् हन्यादस्त्रं प्रहारेण शत्रो गच्छयमच्छयं जलदङ्गरतापेन भवन्ति जडिता भृशं रोञ्छनैर्वामपादेन दरिद्रो भवति ध्रुवं वैरिनाशकरं प्रोक्तं कवचं वश्यकारकं परमेश्वर्यदं चैव पुत्रपुत्रादिवृद्धिदम्। प्रभातसमये चैव पूजाकाले च यत्नतः सायंकाले तथा पाठात् सर्वसिद्धिर्भवेत् ध्रुवं शत्रुरुच्चाटन याति
देशादेवा विच्यतो भवेत् पश्चात् किं कर्तामेति सत्यं सत्यं न संशयः शत्रुणासि करे देवी सर्वसम्पत्करे शुभे सर्वदेव अस्तु ते देवी कालिके त्वां नमाम्यहं कालिके त्वां नमाम्यहं कालिके त्वां नमाम्यहम्।